अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। पश्चिमबङ्गालराज्ये द्वितीयचरणीयनिर्वाचनार्थं प्रचाराभियानस्य अद्य अन्तिमः दिवसः। प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य भाजपादलस्य सर्वे प्रमुखनेतारः कुर्युः प्रचारम्। तृणमूल कांग्रेस दलमपि अन्तिमदिने निवेशयेत् सम्पूर्णां शक्तिम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः द्विदिवसीया सिक्किम राज्यस्य यात्रा अद्य प्रभृति। राज्यस्य स्वर्णजयन्ती समारोहस्य अवसरे 400-कोटिरूप्यकाणां विकासपरियोजनानां कुर्यात् असौ शुभारम्भम्। भारतदेशस्य न्यूजीलैण्डदेशस्य च मिथः मुक्तवाणिज्यसन्धिः अद्य हस्ताक्षरितः स्यात्। आगामिषु 15 वर्षेषु न्यूजीलैण्डदेशः भारते $20 परिमितस्य राशेः निवेशं कुर्यात्। ईरान देशस्य विदेशमन्त्री अब्बास अराघची इत्यसौ अद्य रशिया देशस्य यात्रां कुर्यात्। ट्रम्प इत्यनेन ईरान देशाय वार्तालापपरः उपस्थापितः प्रस्तावः। ट्रम्प स्टार्मर इत्येताभ्यां होर्मुज़सन्धौ गमनागमनस्य पुनरारम्भाय विहिता चर्चा। मैराथन इति धावनप्रतियोगितायाः विश्वाभिलेखः ध्वस्तः। केन्यादेशीयेन सेबेस्टियन सावे इत्याख्येन धावकेन सिद्धः लंदन मैराथन इति धावनप्रतियोगितायां नवीनः विश्वाभिलेखः। प्रथमवारं द्विहोरतः न्यूनकालेन एव सम्पन्नम् अभवत् धावनम्। अथ वार्ताः विस्तरेण। पश्चिमबङ्गालराज्ये द्वितीयचरणीयनिर्वाचनार्थं प्रचाराभियानस्य अद्य अन्तिमः दिवसः अस्ति। प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य भाजपादलस्य सर्वे प्रमुखनेतारः प्रचारं कुर्युः। तृणमूल कांग्रेस इत्येतस्य दलस्य अपि नेतारः अद्य अन्तिमे दिने स्वां सम्पूर्णां शक्तिं प्रचाराभियाने निवेशयेयुः इति। पश्चिमबङ्गालराज्ये द्वितीयचरणीयनिर्वाचनपरे प्रचाराभियानक्रमे प्रधानमन्त्री नरेन्द्रमोदी अद्य बैरक्पुरे विजयसङ्कल्पसभां सम्बोधयेत्। तत्रासौ स्वं बङ्गालाभियानं सुदृढं कुर्वन् प्रातः प्रायः पादोन 12वादनतः भविष्यत्याम् अस्यां जनसभायां केन्द्रप्रशासनस्य उपलब्धीन् प्रकाशयेत्। अवधातव्यं यत् पश्चिमबङ्गालराज्ये द्वितीयचरणस्य निर्वाचनाय एप्रिल मासस्य 29 दिनाङ्के 240 विधानसभासनेषु मतदानं नियतमस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबङ्गालराज्ये भाजपा इत्येतस्य दलस्य पक्षे मतदानं विधातुम् अध्यर्थनां कृतवान्। असौ राज्यवर्तिनी आरामबाग इत्यत्र कथितवान् यत् तृणमूल कांग्रेस इत्येतद्दलं विरुध्य जनानां क्रोधः चरमं प्राप्नोत्। प्रधानमन्त्री मोदी तत्रैव उक्तवान् यत् राज्यस्य हितानां दमनं कुर्वत् तृणमूल प्रशासनं कथमपि प्रशासनयोग्यं नास्ति इति। इस सरकार को या तो गुंडे और मस्तान चलाते हैं या फिर हाई कोर्ट और सुप्रीम कोर्ट के आदेश के बाद सरकार हरकत में आती है। 21वीं सदी का बंगाल विकास के मामले में ऐसी निष्क्रिय सरकार जनता के हितों को कुचलने वाली ऐसी निर्मम सरकार डिजर्व नहीं करता। बंगाल को ऐसी सरकार चाहिए
जो उसके सामर्थ्य के साथ न्याय कर सके, जो बंगाल के लोगों के सपने पूरे कर सके। और ये काम बीजेपी की सरकार ही कर सकती है। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी पश्चिमबंगालस्य बनगांव इत्यत्र विशालजनसभां सम्बोधितवान्। तत्र तेन उक्तं यत् बंगालनिर्वाचनस्य प्रथमचरणे तृणमूल कांग्रेस दलस्य अहङ्कारः पूर्णतः ध्वस्तः, द्वितीयचरणे भाजपादलस्य विजयः सुनिश्चितः स्यात् इति। पहले चरण में टीएमसी का अहंकार टूट गया है। अब दूसरे चरण में बीजेपी सरकार की प्रचंड जीत पक्की होने जा रही है। प्रथम चरणे भांगलो टीएमसीर अहंकार, द्वितीय चरणे निश्चितो बीजेपी सरकार। प्रधानमन्त्रिणः नरेन्द्रमोदिनः द्विदिवसीया सिक्किमराज्यस्य यात्रा अद्य प्रभृति आरभते। सिक्किमराज्यस्य स्वर्णजयन्ती समारोहस्य अवसरे प्रधानमन्त्री तत्र सिक्किमप्रवासं कुर्यात्। अथ तत्र 400 कोटिरूप्यकाणां विकासपरियोजनानां शुभारम्भम् अपि असौ कुर्यात्। प्रधानमंत्री नरेंद्र मोदी ह्यः मन की बात इत्येतस्मिन् कार्यक्रमे जनसंवादं विहितवान्। विविधेषु विषयेषु निजविचारान् अनुभवान् च असौ तत्र प्रस्तुतवान्। एतत् हि मन की बात इत्यस्य 63अधिकैकशततमं संस्करणमासीत्। विशिष्य दुग्धोत्पादानां वंशनिर्मितवस्तूनां वर्धमानं क्षेत्रम् असौ सोदाहरणम् उपस्थापितवान्। अनेकेषां बहुमूल्यानां संरक्षणपरं प्रयासमपि प्रधानमन्त्रीवर्यः विवृतवान्। भारत न्यूजीलैंड इति देशद्वयस्य मध्ये अनेकवर्षाणां संवादात् परं द्विपक्षीयव्यापारसन्धिः अन्तिमचरणे प्राप्तः। सूचनानुसारम् अद्य प्रधानमन्त्रिणं नरेन्द्रमोदिनं न्यूजीलैंड देशस्य च प्रधानमन्त्रिणं क्रिस्टोफर लक्सन इत्येतम् अन्तरा एतस्मिन् सन्धिपत्रे अद्य हस्ताक्षरं स्यात्। सन्ध्यनुसारं भारतस्य प्रतिशतं शतमिताः उत्पादाः न्यूजीलैंड देशे करमुक्ताः स्युः, येन व्यापारसंवर्धनं भविष्यति। अनेन सहैव भारतस्य उद्योगजगते नवावसराः अपि प्राप्ताः भविष्यन्ति। अवधेयमस्ति यत् सन्धेः प्राक् ह्यः न्यूजीलैंड देशस्य वाणिज्यमन्त्री टॉड मैक्ले इत्यसौ सपरिवारं भारतस्य वाणिज्यमन्त्रिणा पीयूष गोयलेन सह आगरास्थितस्य ताजमहल इत्येतस्य यात्राम् अपि विहितवान्। दिल्ली विधानसभायाः एकदिवसीयं विशेषसत्रं श्वः अर्थात् मंगलवासरे 28 दिने प्रातः 11 वादने पुरातने सचिवालये समारप्स्यते। एतस्मिन् सन्दर्भे उपराज्यपालवर्यस्य स्वीकृतेः अनन्तरम् अष्टम्याः विधानसभायाः पञ्चमं सत्रं प्रारम्भं कर्तुम् अधिसूचना प्रकाशितं गतास्ति। दिल्ल्याः विधानसभाध्यक्षः विजेन्द्रगुप्ता इत्यसौ अपि विज्ञापितवान् यत् उपराज्यपालवर्येण अष्टम्याः विधानसभायाः चतुर्थसत्रस्य तत्कालप्रभावेण सत्रावसानम् उद्घुष्टमस्ति। अनेन औपचारिकादेशेन सहैव प्रवर्तमानानि सत्राणि समाप्तानि अभवन्। एकदिवसीय विशेषसत्रार्थं दिल्ली विधानसभा सचिवालयद्वारा सर्वाः अपि आवश्यकव्यवस्थाः पूर्णाः कृताः सन्ति इति। वाशिंगटन डीसी इत्यत्र संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य कार्यक्रमे सञ्जातस्य गोलिकावर्षणं प्रधानमन्त्री नरेन्द्र मोदिना निन्दितं। प्रधानमन्त्रिणा सामाजिकसञ्जालपटले एक्स इत्यत्र लिखितं वाशिंगटन डीसी इत्येतस्य वसतिगृहे अद्यतनघटनायां राष्ट्रपतेः ट्रम्प इत्यस्य प्रथममहिलायाः उपराष्ट्रपतेः च कुशलतायाः सूचनया हर्षः अभवत्। अहं तेषां सुरक्षायै लोककल्याणाय च शुभाशंसाः प्रेषयामि। लोकतन्त्रे हिंसायाः किञ्चिदपि स्थानं नास्ति, एतस्याः निन्दा अनिवार्या अस्ति इति।
ईरान देशस्य विदेशमन्त्री अब्बास अराघची इत्यसौ अद्य रशिया देशस्य यात्रां कुर्यात्। ट्रम्प इत्यनेन ईरान देशाय वार्तालापपरः प्रस्तावः उपस्थापितः अस्ति। ट्रम्प स्टार्मर इत्येताभ्यां हॉर्मुज़ सन्धौ गमनागमनस्य पुनरारम्भार्थं चर्चा अपि विहिता। स्लोवेनिया देशस्य राष्ट्रपतिपदासीनया नताशा पेरक्मुसार इत्यनया प्रधानमन्त्रिपदे कस्यापि प्रत्याशिनः नामोद्घोषणं निराकृतं, यतोहि निर्वाचनक्रमे केनापि दलेन स्पष्टं बहुमतं न अवाप्तम्। इदानीं संसदीयसदस्यानाम् एतत् दायित्वमस्ति। तैः 14 दिनाभ्यन्तरमेव नवीनः प्रधानमन्त्री चेतव्यः इति। बहुमते 46 मतानाम् अभावात् स्लोवेनियादेशे राजनीतिकगतिरोधः वर्धितः अस्ति। वर्तमानप्रधानमन्त्रिणः रॉबर्ट गोलोब इत्येतस्य जीएस इति दलम् अथ जेनेज जान्सा इत्येतस्य च एसडीएस इति दलं शासनं निर्मातुम् असफले अभवताम्। अधुना संसदि पुनः प्रयासाः भविष्यन्ति, अन्यथा तृतीयचरणस्य मतदानम् आयोजितं भविष्यति। मैराथन इति धावनप्रतियोगितायाः विश्वाभिलेखः ध्वस्तः जातः। केन्यादेशीयः सेबेस्टियन् सावे इत्यसौ 2 होरातः न्यूनकालेन एव मैराथन इति धावनस्य पूरयिता प्रथमः पुरुषः सिद्धः। सः गतदिने लण्डन् मैराथन इति धावनप्रतियोगितायां होराद्वयस्य पूर्णात् 30 पलपूर्वम् एव धावनं पूरयित्वा नूतनं विश्वाभिलेखं स्थापितवान्। अवधेयमस्ति यत् 31 वर्षीयः सावे इत्यसौ अधुना यावत् कदापि मैराथन इति दीर्घधावने न पराभूतः अस्ति इति। अतः पूर्वं केल्विन् किप्टम् इत्येतस्य शिकागो मैराथन इति प्रतियोगितायां दीर्घधावनस्य विश्वाभिलेखः 2 होरा 35 पलासु स्थितः आसीत् इति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।